चतुष्पञ्चाशम् संभाषणम् स्वादिष्टम् भोजनम्। अम्बा महती बुभुक्षा भवति। शीघ्रं भोजनं परिवेशयतु। वत्स भोजनार्थं सर्वान् आह्वयतु। सर्वे शीघ्रं आगच्छन्तु। अद्य ओदनं सारः व्यञ्जनं क्वथितं पर्पटः पायसं च अस्ति। अद्य कः विशेषः? अद्य रामनवमी भोः, अतः पायसं कृतवती। अम्ब अद्य व्यञ्जने लवणमेव न योजितवती, लवणं परिवेशयतु। अहो विस्मृतवती, स्वीकरोतु लवणम्। अम्ब सारः कटुः अस्ति, घृतम् आवश्यकम्। जलजे क्वथितं परिवेशयतु, वृन्ताकस्य खलु क्वथितम् अतः खण्डाः मा सन्तु। वत्स पायसं कथमस्ति? पायसं बहु स्वादिष्टम् अस्ति। पायसं रुचिकरं, परं तक्रम् आम्लम् अस्ति, मम अवलेहः आवश्यकः। तथैव जलमपि आवश्यकम्। अद्य व्यञ्जनं कोऽपि न खादति, यतः तत्र लवणमेव नास्ति। सावधानं भोजनं कुर्वन्तु, किम् आवश्यकम्? अद्य भोजनं तावत् सम्यक् नासीत्। नहि अम्ब, भगिनी असत्यं वदति, भोजनं अतीव स्वादिष्टम् आसीत्।